सर्वेभ्यः। भाषापाकः प्रथमः इत्यस्य अद्य चतुर्थः पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके आहत्य 8 प्रकरणानि विद्यन्ते। तत्र अद्यतनवर्गे अन्ये विषयाः इति अन्तिमं प्रकरणं प्रारभामहे। अस्य प्रकरणस्य अध्ययनार्थं 2 वर्गौ आवश्यकौ। अद्य आदिस्थाः केचन पाठाः, अग्रिमवर्गे च अवशिष्टाः पाठाः इति क्रमेण अध्ययनं कुर्मः। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 92तमः 93तमः च पाठः उद्देश्यविधेयभावस्य विषये चर्चां करोति। अयं विषयः क्लिष्टः अस्ति, अतः ध्यानं दत्त्वा शृण्वन्तु। तत्र सर्वप्रथमं किं नाम उद्देश्यं, किं नाम विधेयम् इति पश्यामः। यत्र एकं पदार्थम् उद्दिश्य तस्य विषये किञ्चित् नूतनं विधानं क्रियते. So you already know certain entity, say some Devadatta, you know a person called Devadatta, and then somebody tells you, this Devadatta is my father. So idanim ज्ञातपूर्वः अयं देवदत्तः तस्य विषये किञ्चित् नूतनं विधानं कृतं, that he is the father of such and such person. एतादृशं यत्र भवति तत्र उद्देश्यविधेयभावः अस्ति इति उच्यते. उद्देश्य means an already known entity like Devadatta. Videya means the new information that is being revealed, that is, he is a father. Ataha yam uddishya yasya vishaye vidhanam krutam tat uddeshyam. Yad vidhanam krutam, whatever is the new information, tad vidheyam. Yatha देवदत्तं प्रति निर्देशं कृत्वा तस्य विषये पितृत्वस्य विधानं करणीयम् अस्ति चेत् देवदत्तः मम पिता इति वाक्यं विधीयते. In this sentence, the speaker and the listener both are aware of who is Devadatta, so that is the uddeshya. The listener gets a new information that the Devadatta is Pita, therefore Pita iti vidheyam. Anena prakareण Sita mama mata ityatra Sita is the entity that is being discussed, that is the uddeshyam. Mata is the new information that is being revealed, that is the vidheyam. एतानि तु सरलानि उदाहरणानि. इदानीं किञ्चित् विस्तरेण पश्यामः. अयं देवदत्तः बुद्धिमान्. कश्चन देवदत्तः अस्ति, तस्य विषये निर्देशं कृत्वा नो चेत् तं प्रति उद्दिश्य किमुच्यते, अयं देवदत्तः बुद्धिमान् अस्ति. इदानीं देवदत्तस्य विषये बुद्धिमत्ता इति नूतनः गुणः स्पष्टीभवति. अतः देवदत्तः इति उद्देश्यं बुद्धिमान् इति तत्र विधेयम्. परन्तु यदि कश्चन मनुष्यः परीक्षायाम् उत्तमान् अंकान् प्राप्तवान्, सः बुद्धिमान् अस्ति इति ज्ञायते, तदनन्तरम् अयं बुद्धिमान् मनुष्यः देवदत्तः इति यदा उच्यते, तर्हि तत्र बुद्धिमान् इति उद्देश्यम्. Because you already know a person, you don't know his name, but you know the person, he has scored good marks in the exam, he is intelligent, and now you are revealing his identity. Ayam buddhiman manushyaha
देवदत्तः। अत्र तानि एव त्रीणि पदानि सन्ति. Same three words are used in the previous sentence and the next sentence. परन्तु अत्र अयं बुद्धिमान् देवदत्तः इत्यत्र बुद्धिमान् इति ज्ञातपूर्वः विषयः. Some child has got good marks in the exam. He is already known to be intelligent. Now the identity is being revealed. अतः अयं बुद्धिमान् देवदत्तः इत्यत्र बुद्धिमान् इति उद्देश्यं, देवदत्तः इति विधेयम्. अतः वाक्यस्य सन्दर्भः कः, वाक्यस्य आशयः कः, केन प्रकारेण वाक्यस्य उच्चारणं भवति इति सर्वान् विषयान् दृष्ट्वा तत्र किम् उद्देश्यं, किं विधेयम् अस्य निर्णयः भवति. एकम् अन्तिमम् उदाहरणं पश्यामः. मित्रम् आगतवत्. अत्र मित्रं ज्ञातपूर्वविषयः. तस्य विषये आगमनक्रिया इति नूतनं किञ्चिदुच्यते. अत्रापि मित्रम् इति उद्देश्यम्, आगतवत्, the new information that is being revealed, इति विधेयम्. अनेन प्रकारेण वाक्ये यत्र विशिष्टं पदार्थम् अनुसृत्य नूतनस्य विषयस्य ज्ञानं कार्यते, विधानं क्रियते, तत्र ज्ञातपूर्वः विषयः उद्देश्यं, नूतनः विषयः विधेयम्. अनेन प्रकारेण उद्देश्यं तथा विधेयम् एतयोः अर्थः ज्ञायते. इदानीम् उद्देश्यविधेयभावस्य विषये अधिकं ज्ञातुं तत्र विशेषणविशेष्यभावः इत्यनेन सह उद्देश्यविधेयभावः इत्यस्य कः सम्बन्धः, नो चेत् द्वयोः मध्ये को भेदः इति अपि स्पष्टरूपेण ज्ञातव्यम्. अतः आदौ विशेषणविशेष्यभावस्य विषये किञ्चित् पश्यामः. अयं विषयः सामान्यरूपेण जनैः ज्ञायते. विशिष्यते, क्वालिफैड् अनेन इति विशेषणम्. सो यः गुणवाचकः शब्दः कस्यचन पदार्थस्य विशिष्टं धर्मं स्पष्टीकरोति. सो दिस इज अ फ्लावर and this is a red colored flower. So raktam pushpam, no chit पीतं पुष्पम्. एतादृशेषु स्थलेषु पीतम् इति गुणवाचकः शब्दः पुष्पम् इत्यस्य विशिष्टं धर्मं स्पष्टीकरोति. अतः अत्र पीतम् इति विशेषणं, पुष्पम् इति विशेष्यम्. अनेनैव प्रकारेण दीर्घा रज्जुः, विकसितं कमलं, वह्निमान् पर्वतः, एतादृशेषु स्थलेषु दीर्घा, विकसितं, वह्निमान् एतानि सर्वाणि विशेषणानि सन्ति. विशेषणानां विषये अन्यः अपि कश्चन विषयः प्रायेण सर्वैः ज्ञायते. विशेषणवाचकशब्दाः सामान्यरूपेण विशेष्यनिघ्नाः सन्ति. What is विशेष्यनिघ्न? पूर्वस्मिन् वर्गे संख्यायाः अध्ययनसमये अपि मया उक्तं. सामान्यरूपेण शब्दानां लिङ्गस्य आधारेण गणद्वयं क्रियते. ते शब्दाः येषां विशिष्टं लिङ्गं नास्ति, अपितु त्रिषु अपि लिङ्गेषु तेषां रूपाणि विशेष्यम् अनुसृत्य भवन्ति, ते शब्दाः विशेष्यनिघ्नाः इति नाम्ना ज्ञायन्ते. यथा उन्नतः बालकः, उन्नता बालिका, उन्नतं मित्रम्. उन्नत इति शब्दः त्रिषु अपि लिङ्गेषु दृश्यते. तत्र विशेष्यस्य यद् लिङ्गं, विशेष्यस्य यद् वचनं, विशेष्यस्य या विभक्तिः, तेषु एव वचनेषु, लिङ्गेषु, विभक्तिषु वा उन्नत इति शब्दः अपि प्रयुज्यते. एतादृशाः शब्दाः
विशेष्यनिघ्नशब्दाः सन्ति इति नाम्ना ज्ञायते। द्वितीयः भेदः नियतलिङ्गशब्दाः। नियत मीन्स् फिक्स्ड, येषां लिङ्गं निश्चितमस्ति। मित्रम् इति नपुंसकलिङ्गे शब्दः फ्रेंड सखा इत्यस्मिन् अर्थे प्रयुज्यते। तत्र तस्य पुल्लिङ्गे नो चेत् स्त्रीलिङ्गे रूपं न भवति। पुल्लिङ्गे विद्यमानः मित्रः इति शब्दः भिन्नार्थकः, तस्य मित्रम् इत्यनेन सह न कश्चन सम्बन्धः। अनेन प्रकारेण केचन शब्दाः विशिष्टेषु लिङ्गेषु एव प्रयुज्यन्ते। एते शब्दाः नियतलिङ्गशब्दाः इति नाम्ना ज्ञायन्ते। अत्र विशेषणवाचकशब्दाः सामान्यरूपेण विशेषनिघ्नाः एव सन्ति। अतएव विशेषणस्य विषये संस्कृते एका कारिका बहु प्रसिद्धा वर्तते। यद् लिङ्गं यद् वचनं या च विभक्तिः विशेष्यस्य तद् लिङ्गं तद् वचनं सा च विभक्तिः विशेषणस्यापि। सरलः अर्थः। विशेष्यस्य यत्किमपि लिङ्गं भवेत्, पुल्लिङ्गं स्त्रीलिङ्गं नपुंसकलिङ्गं, यत्किमपि वचनं भवेत्, या काचित् विभक्तिः भवेत्, तत्सर्वं विशेषणस्य विषये अपि प्रयोक्तव्यम् इति अस्याः कारिकायाः अर्थः। अतएव मधुर इति शब्दः मधुरः अपूपः अस्ति। मधुरां शर्करां खादामि, मधुरे फले मम आसक्तिः। अनेन प्रकारेण विशेष्यम् अनुसरति। बुद्धिमान् राजा, बुद्धिमती राज्ञी, बुद्धिमत् मित्रम् इति अन्यानि उदाहरणानि। अनेन प्रकारेण यत्र कस्यचन पदार्थस्य विषये अधिकः विशेषधर्मः कश्चित् उच्यते, तत्र सः शब्दः इत्युक्ते धर्मवाचकः शब्दः विशेषणम् अस्ति इति नाम्ना ज्ञायते। इदानीं विशेषणविशेष्यभावः तथा च उद्देश्यविधेयभावः, एतयोः मध्ये कीदृशः सम्बन्धः अस्ति, कः भेदः अस्ति इति बहूनाम् उदाहरणानाम् आधारेण पश्यामः। ध्यानं दत्वा शृण्वन्तु। तत्र इफ् यू टेक अ सेंटेंस यज्ञदत्तः प्रवीणः अस्ति and you take another sentence प्रवीणः यज्ञदत्तः गच्छति, तर्हि तत्र प्रथमे वाक्ये यज्ञदत्तः इति ज्ञातपूर्वः मनुष्यः, तस्य विषये प्रावीण्यम् इति नूतनः गुणः उच्यते। अतः अत्र प्रवीणः इति शब्दः विधेयम्, यज्ञदत्तः इति शब्दः उद्देश्यम्। परन्तु द्वितीये वाक्ये प्रवीणः यज्ञदत्तः गच्छति इत्यत्र यज्ञदत्तस्य प्रावीण्यस्य विधानं न क्रियते। We are not revealing a new information about the Yajnadatta that he is Pravina. The new information that is being revealed is that he is going. गमनक्रिया इति नूतनः विषयः तत्र उक्तः अस्ति। यज्ञदत्तः कीदृशः? यज्ञदत्तः प्रवीणः। अतः अत्र प्रवीणः तथा यज्ञदत्तः एतयोः मध्ये विशेषणविशेष्यभावः अस्ति। अनेन प्रकारेण समानौ एव शब्दौ, परन्तु वाक्ये तयोः कथं रचना कृता अस्ति, वाक्यस्य कः सन्दर्भः, एतत् सर्वं दृष्ट्वा तत्र उद्देश्यविधेयभावः अस्ति, नो चेत् विशेषणविशेष्यभावः अस्ति इति सर्वम् अस्माभिः ज्ञेयम्। अन्यानि अपि उदाहरणानि सन्ति। दुःखं नष्टं जातं, दुःखस्य विषये नूतनम् उच्यते, गॉन्, नष्टम्। अतः अत्र उद्देश्यविधेयभावः अस्ति, परन्तु नष्टस्य दुःखस्य विस्मरणं जातम्। अत्र विधेयं किमस्ति इति चेत् विस्मरणं। सो दैट्स् अ सेपरेट टॉपिक।
we are only focusing on the entries that are written in the bold. अतः तत्र नष्टस्य दुःखस्य इत्यत्र विशेषणविशेष्यभावः अस्ति. Dukkha is not told to be nashta, but that dukkha which is nashta is being referred and something else is being told. Sharkara madhura asti. शर्करायाः माधुर्यं तत्र नूतनरूपेण उच्यते, अतः अत्र उद्देश्यविधेयभावः अस्ति. मधुरां शर्करां खादामि. सा शर्करा या मूलरूपेण मधुरा अस्ति इति ज्ञातं, तस्याः विषये खादनक्रियायाः निर्देशः क्रियते. अतः मधुरां शर्कराम् इति विशेषणविशेष्यभावः. वृक्षः उन्नतः अस्ति इति उद्देश्यविधेयभावः. त्वया उन्नतः वृक्षः कर्तनीयः. अत्र कर्तनीयः इति विधेयं, परन्तु तत् त्यजामः. उन्नतः वृक्षः इत्यत्र तु विशेषणविशेष्यभावः अस्ति. कीदृशः वृक्षः कर्तनीयः? सः वृक्षः यः उन्नतः अस्ति, already known, because if you don't know who is the unnata vriksha, you cannot cut it. You already know that a certain vriksha is unnata. सः कर्तनीयः. मित्रम् आगतवत्. मित्रस्य विषये आगमनक्रियायाः निर्देशः क्रियते. अत्र उद्देश्यविधेयभावः अस्ति. आगतवत् मित्रं देवदत्तः. आगतवत् इति मित्रस्य विषये अधिकं धर्मं वदति. So who is Devadatta? The person who has come is Devadatta. अतः अत्र देवदत्तः इति विधेयं तत् त्यजामः. आगतवत् इति मित्रस्य विशेषणरूपेण प्रयुज्यते. So here practice is required. वाक्यं दृष्ट्वा तत्र सन्दर्भः कः अस्ति, तस्य वाक्यस्य कः आशयः, एतत् सर्वं दृष्ट्वा तत्र उद्देश्यविधेयभावः अस्ति उत विशेषणविशेष्यभावः अस्ति इति ज्ञेयम्. तत्र पूर्वं मया उक्तं विशेषणविशेष्यभावस्य विषये यद् लिङ्गं यद् वचनम् इति वाक्यं प्रयुज्यते. इत्युक्ते सामान्यरूपेण विशेष्यस्य यद् लिङ्गं यद् वचनं या विभक्तिः सा एव विशेषणस्य विषये अपि प्रयुज्यते. एतादृशः नियमः उद्देश्यविधेयभावस्य विषये नास्ति. उद्देश्यविधेयभावस्य विषये उद्देश्यस्य विधेयस्य वा लिङ्गं वचनं भिन्नं भवितुम् अर्हति. बहूनि उदाहरणानि पश्यामः, तत्र अयं विषयः स्पष्टी भवेत्. एषः मम मित्रम्. So there is a boy and you are pointing to that boy, so you say एषः. तत्र पुल्लिङ्गम् अस्ति, परन्तु मित्रम् इति शब्दः नियतलिङ्गः, सः नपुंसकलिङ्गे एव प्रयुज्यते. अतः किं वदामः? एषः मम मित्रम्. एषः इति उद्देश्यं, मित्रम् इति विधेयम्. अतः एतत् मम मित्रम् इति वाक्यं. If you are pointing to a boy and saying etat mama mitram, this is not correct. If you are pointing to a girl, it should be esha mama mitram. अनेन प्रकारेण उद्देश्यस्य लिङ्गं विधेयस्य लिङ्गम् अत्र भिन्नम् अस्ति. अहिंसा परमो धर्मः. अहिंसायाः विषये विधानं क्रियते. किमुच्यते? इयम् अहिंसा एव परमः धर्मः अस्ति. अतः अहिंसा इति उद्देश्यं, परमः धर्मः इति विधेयम्. दुर्बलस्य बलं हरिः. बलम् इति नित्यनपुंसकलिङ्गः शब्दः उद्देश्यरूपेण प्रयुक्तः. किं बलं? तर्हि नूतनं विधानं कृतमस्ति, हरिः इत्येव बलम्. अतः हरिः इति विधेयम्. अत्रापि द्वयोः शब्दयोः लिङ्गे भेदः अस्ति. गणेशस्य वाहनं मूषकः. वाहनम् इति नित्यनपुंसकलिङ्गशब्दः
उद्देश्यरूपेण प्रयुक्तः अस्ति। मूषकः इति पुल्लिङ्गः शब्दः विधेयरूपेण प्रयुक्तः अस्ति। विदेशेषु धनं विद्या, धनम् इति नपुंसकलिङ्गवाचकः शब्दः उद्देश्यम्, विद्या इति स्त्रीलिङ्गः शब्दः विधेयम्। दरिद्राः ते कृपापात्रम्, ते इत्युक्ते तव, कृपापात्रम्, they are eligible of getting your कृपा। सो दरिद्राः इत्यत्र बहुवचने पुल्लिङ्गे प्रयोगः अस्ति। कृपापात्रम् इति शब्दः तादृशः एव प्रयुज्यते, अतः तत्र नपुंसकलिङ्गे एकवचने प्रयोगः अस्ति। अतः अत्र केवलं लिङ्गमेव न, अपि तु वचनम् अपि उद्देश्यस्य विधेयस्य च भिद्यते। प्रतिभा प्रयत्नादयः काव्यस्य हेतुः। व्हाट अ ब्यूटिफुल स्टेटमेंट। प्रतिभा प्रयत्नादयः पुल्लिङ्गे अस्ति, बहुवचने अस्ति। हेतुः पुल्लिङ्गे अस्ति, एकवचने अस्ति। उद्देश्यविधेयोर्मध्ये भेदः दृश्यते। अत्र वेदाः प्रमाणम्, वेदास् आर् दि अथॉरिटी। वेदाः इति पुल्लिङ्गे बहुवचने उद्देश्यरूपेण प्रयोगः, प्रमाणम् इति नपुंसकलिङ्गे एकवचने विधेयरूपेण प्रयोगः। दिस् लास्ट लाइन हैज अ टाइपिंग मिस्टेक, इट शुड बी विधेय, विधेयरूपेण प्रयोगः। अनेन प्रकारेण उद्देश्य विधेय भावस्य विषये यद् लिङ्गं यद् वचनम् इति नियमः न आवश्यकः। उद्देश्य विधेय भावस्य विषये इतोपि द्वौ विषयौ ज्ञेयौ। तत्र प्रथमः विषयः सामान्यरूपेण यद तथा तद इति द्वयोः शब्दयोः आधारेण अपि उद्देश्यविधेयभावः वाक्ये प्रदर्शितः वर्तते। वस्तुतः अयं विषयः सरलः। किमर्थमिति चेत् तत्र यद् इति पदम् उद्देश्येन सह अन्वेति, तद् इति पदं विधेयेन सह अन्वेति। यथा शैत्यं हि यत् सा प्रकृतिः जलस्य। कोल्डनेस, which is a known entity, is the natural quality of water. अत्र शैत्यं हि यत् इत्यनेन अस्माभिः शैत्यं ज्ञातपूर्वम् अस्ति इति आशयः। अतः शैत्यम् इति उद्देश्यं, यत् इत्यनेन सह तस्य अन्वयः क्रियते। प्रकृतिः इति विधेयं, सा इत्युक्ते तत् इत्यनेन सह अस्य शब्दस्य अन्वयः क्रियते। चिररुग्णस्य यन्मरणं सः तस्य विश्रामः। अत्र मरणम् इति विषयः ज्ञातपूर्वः, तस्य विषये यत् इति शब्देन सह अन्वयः भवति, तद् उद्देश्यं। विश्रामः इति विधेयं, सः इति शब्देन तस्य अन्वयः भवति। अग्ने या दाहिका शक्तिः, सः तस्य स्वभावः। सा इति मुद्रणदोषः, सः तस्य स्वभावः। अत्र शक्तिः इति उद्देश्यं, या इत्यनेन सह तस्य अन्वयः, स्वभावः इति विधेयं, सः इत्यनेन सह तस्य अन्वयः। अनेन प्रकारेण केषुचित् वाक्येषु उद्देश्यस्य अन्वयः यद् इति सर्वनाम्ना सह भवति, विधेयस्य अन्वयः तद् इति सर्वनाम्ना सह कृतः दृश्यते। उद्देश्यविधेयभावस्य विषये अन्तिमः विषयः अस्माभिः यः ज्ञेयः, प्रकृतिविकृतिस्थले अपि उद्देश्यविधेयभावः दृश्यते। किं नाम प्रकृतिविकृतिस्थलम्? Some kind of transformation is called prakriti vikruti bhavaha. So there is a nirdhana person and he gets a lottery and he becomes rich. So nirdhana is the original state, that is called prakriti.
Being dhanika is the transformed state that is called vikruti. So vikruti does not mean anything bad. सामान्य रूपेण प्रांतीय भाषासु विकृति इत्यस्य अर्थः विचित्राकृतिः, सम वियर्ड थिंग इत्यस्मिन् अर्थे अयं शब्दः प्रयुज्यते. संस्कृते अपि तादृशः प्रयोगः दृश्यते, परन्तु अत्र अस्मिन् सन्दर्भे विकृति simply means transformed state. Another example, mrittika. You take some clay and convert it into a pot. So mrittika iti prakrutihi, the transformed state, pot. घटः इति विकृतिः. अनेन प्रकारेण प्रकृतिविकृतिभावः यत्र अस्ति तत्र अपि उद्देश्यविधेयभावः दृश्यते. निर्धनः धनिकः जातः. Now this should be obvious. निर्धन इति ज्ञातपूर्वः विषयः, अतः तदुद्देश्यम्. धनिकः इति नूतनं किञ्चित् तस्य विषये उच्यते, अतः तद्विधेयम्. पामरः पण्डितः अभवत्. पामरः इत्युक्ते मूढः, पण्डितः अभवत्. पूर्वं पामरः आसीत्, तद् ज्ञातं, तदुद्देश्यम्. इदानीं पण्डितत्वं प्राप्तं, पण्डितः अभवत्, तद्विधेयम्. प्रकृतिविकृतिभावस्य विषये कः अन्यः विशेषः इति चेत्, प्रकृतिविकृतिभावस्य सन्दर्भे एकः एव पदार्थः, तस्य पूर्वावस्था तथा च अनन्तरं विद्यमाना और उत्तरावस्था, the same entity but the previous state and the next state, these are being discussed in the प्रकृति विकृति भाव. एतादृशेषु स्थलेषु सामान्य रूपेण उद्देश्यस्य तथा च विधेयस्य लिंगम वचनम समानमेव भवति, परन्तु केषुचन स्थलेषु उद्देश्यस्य विधेयस्य च वचनं कुत्रचित् लिंगम अपि भिन्नम् अस्ति इति दृश्यते. यदि प्रकृति विकृति भाव स्थले, and this rule is only for prakriti vikriti bhava, it is not for the things we discussed earlier. यदि प्रकृति विकृति भाव स्थले उद्देश्यस्य तथा च विधेयस्य लिंगम नो चेद वचनम भिन्नम अस्ति, तर्हि तादृशेषु स्थलेषु क्रियापदं सामान्य रूपेण विधेयम् अनुसरति. इत्युक्ते क्रियापदस्य वचनं किम् इति पृच्छामश्चेत् विधेयस्य वचनं किं तद् द्रष्टव्यं, तादृशं क्रियापदस्य वचनं लेखनीयम्. यथा सुवर्णं कुण्डले भवतः, gold is converted into earrings or ornaments. तत्र सुवर्णम् इति उद्देश्यं तद् एकवचने अस्ति. कुण्डले इति विधेयं तत् द्विवचने अस्ति, because a bar or a lump of gold was converted into two kundalas, so we use it in the dvivachanam. इदानीं तत्र सुवर्णं कुण्डले भवति इति वक्तव्यम् उत सुवर्णं कुण्डले भवतः इति वक्तव्यम्. So suvarnam is ekavachanam, kundale is dvivachanam. When you have to use a kriyapada, we are in a dilemma. Suvarnam kundale bhavati iti vaktavyam, uta suvarnam kundale bhavataha iti vaktavyam. इति प्रश्ने प्राप्ते अत्र सामान्य रूपेण विधेयस्य अनुसरणं क्रियापदस्य विषये क्रियते. So who is videya? It is kundala. Which vachana it is? It is in the dvivachana. अतः भवतः इति द्विवचनस्य प्रयोगः करणीयः. मृत्तिका घटाः भवन्ति. मृत्तिका is just clay, एकवचने.
घटाः, many pots are made from that clay. घटाः इति बहुवचने, अतः अत्र घटाः इति विधेयस्य अनुसरणं कृत्वा भवन्ति इति क्रियापदम् अपि बहुवचने प्रयुज्यते। वृक्षाः नौका भवति। वृक्षाः इति उद्देश्यं, नौका इति विधेयम्। Many trees are cut down and one boat is made. अत्र नौका इति विधेयस्य एकवचनम् अनुसृत्य भवति इति शब्दस्य एकवचने प्रयोगः क्रियते। अनेन प्रकारेण यत्र प्रकृतिविकृतिभावस्य विषये प्रकृत्याः वचनं विकृत्याः च वचनं भिन्नम् अस्ति, तत्र क्रियापदं विधेयम् एव अनुसरति। इदानीम् अस्मिन् सन्दर्भे कश्चन सूक्ष्मः विषयः वक्तव्यः। वस्तुतः if you look up your Bhashapaka book, chapter number 93, it will be written Suvarnam Kundale Bhavati iti Vaktavyam. भाषापाकः प्रथमः इत्यस्मिन् पुस्तके किमुक्तमस्ति? सुवर्णं कुण्डले भवति इति वक्तव्यम् इति उक्तमस्ति। परन्तु if you go to Bhashapaka 2, the second version of the book, in Bhashapaka 2, the same topic, Uddeshya Videya Bhava, has been discussed in even more details. Tatra Praudha Granthasya Pramanyam Dattva Suvarnam Kundale Bhavataha इत्येव प्रयोगः उचितः अस्ति इति ज्ञापितम् अस्ति. So Bhashapaka 1 was written before, Bhashapaka 2 was written later. So you can consider it as a correction done in Bhashapaka 2. अतः भाषापाकः 1 अस्मिन् पुस्तके क्रियापदम् उद्देश्यम् अनुसरति इति निर्दिष्टमस्ति, परन्तु भाषापाकः 2 अस्मिन् विषये प्रौढग्रन्थप्रामाण्यं दत्वा, by giving references to the scholarly texts, क्रियापदं विधेयम् अनुसरति इति स्पष्टीक्रियते। अतः मया अपि अत्र क्रियापदं विधेयम् अनुसरति इत्येव पाठितम् अस्ति। अनेन प्रकारेण पुस्तके किञ्चित् भिन्नरूपेण लिखितमस्ति, मया अत्र भिन्नरूपेण वृद्धरूपेण प्रतिपादितमस्ति, परन्तु अयं दोषः नास्ति। प्रौढग्रन्थस्य अध्ययनं क्रियते चेत् क्रियापदं विधेयम् अनुसरति इत्येव सिद्धान्तः अत्र प्रकृतिविकृतिभावस्य विषये प्रतिपादितः दृश्यते। अनेन प्रकारेण अत्र एतयोः द्वयोः अपि पाठयोः मिलित्वा उद्देश्यविधेयभावस्य विषये भिन्नाः विषयाः प्रोक्ताः वर्तन्ते। अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 92तमः 93तमः च पाठः समाप्तः। भाषापाकः प्रथमः अस्मिन् पुस्तके विद्यमानः 94तमः पाठः संहिता तथा सन्धिः एतयोः विषये विवृणोति। तत्र द्वयोः वर्णयोः उच्चारणं यदा विना विलम्बं क्रियते तदा तयोः मध्ये संहिता अस्ति इति व्याकरणशास्त्रे उच्यते। सो किं नाम संहिता? Pronunciation of two letters without any kind of gap or pause in between is called samhita. किम् उदाहरणं? नदी वहति इति वाक्यं यदि वदामः तदा नदी इति शब्दे वस्तुतः चत्वारः वर्णाः सन्ति। There is न, there is अ, there is द, there is ई। परन्तु नदी इत्यस्य उच्चारणसमये
एतेषां वर्णानाम् उच्चारणं यदा क्रियते तदा तेषां मध्ये पॉज विलम्बः विरामः न स्वीक्रियते. You don't say न and take a minor pause and say दी. You say the word नदी in one stroke. अतः अत्र न तथा अ तथा द तथा इ एतयोः मध्ये विरामः नास्ति. अत्र संहिता अस्ति इति उच्यते. Pronunciation without a break, without a pause is called samhita. Similarly, वहति इति शब्दस्य मध्ये अपि संहिता अस्ति. व अ ह अ त इ इत्यत्र विरामः न स्वीक्रियते, अतः तत्र संहिता अस्ति. अतः एकस्मिन् शब्दे विद्यमानाः ये केऽपि वर्णाः तेषु सर्वेषु संहिता अवश्यं वर्तते. परन्तु द्वौ भिन्नौ शब्दौ यदि स्तः तर्हि तत्र प्रथमशब्दस्य अन्ते विद्यमानः वर्णः तथा च द्वितीयशब्दस्य प्रारम्भे विद्यमानः वर्णः एतयोः मध्ये संहिता भवतः विवक्षाम् अनुसरति. Your choice. Vivaksha is your intention of speaking. So when you want to speak the sentence Nadi Vahati, you must have a samhita inside Nadi and you must have a samhita inside Vahati. But while talking about the two words together, दकारोत्तरः यः ईकारः तस्माद् अनन्तरं विरामं स्वीकृत्य वकारस्य उच्चारणं शक्यं. नदी वहति. नो चेत् दकारोत्तरात् इकारात् अनन्तरं विरामं विना वकारस्य उच्चारणं शक्यं. नदी वहति. अनेन प्रकारेण वाक्ये विद्यमानौ यौ द्वौ शब्दौ तयोः मध्ये संहिता विवक्षाम् अनुसरति. विवक्षा means your choice, your intention of speaking. So विवक्षाम् अनुसरति. परन्तु एकस्मिन् शब्दे ये भिन्नाः वर्णाः विद्यन्ते तेषु संहिता नित्या अस्ति. अन्य कुत्र कुत्र संहिता नित्या अस्ति? तर्हि तस्मिन् संदर्भे एका कारिका व्याकरणे प्रसिद्धा अस्ति. संहितैकपदे नित्या. नित्या धातूपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षाम् अपेक्षते. संहिता कुत्र कुत्र नित्या कंपल्सरी. What is a samhita? Continuous pronunciation. Lack of pause is called samhita. So संहिता कुत्र कुत्र नित्या इत्युक्ते कंपल्सरी. संहिता कुत्र कुत्र कंपल्सरी अस्ति? संहिता एकपदे नित्या. If there is one word, between the letters of that word there must be samhita. So dasharatha इत्यत्र द श र थ इति न वक्तव्यम्. दशरथ इत्यत्र वर्णानाम् उच्चारणसमये विरामः न स्वीकर्तव्यः. एकस्मिन् पदे संहिता नित्या अस्ति. उपसर्गः तथा धातुः एतयोः मध्ये अपि संहिता नित्या अस्ति. तत्र व्याकरणदृष्ट्या उपसर्गः इति भिन्नं पदं, धातुरूपम् इत्युक्ते तिङन्तम् इति भिन्नं पदम्. So technically when you say agachati, there are two words over there. Very few people know this. From the point of view of grammar, a is a separate word, gachati is a separate word. परंतु सामान्य रूपेण आ तथा गच्छति एतयोः मध्ये विरामः न स्वीक्रियते. Unlike nadi vahati, where two words are distinctly clear because you can say nadi and take a pause and say vahati, तादृशम् आगच्छति इत्यस्य विषये न भवति. तादृशं प्रवहति इत्यस्य विषये न भवति. किमर्थं न भवति इति चेत् अत्र नियमः अस्ति. धातुः तथा उपसर्गः एतयोः उच्चारणस्य मध्ये विरामः न स्वीकर्तव्यः. So tinganta and upasarga are two different padas.
Therefore, this ekapade clause does not capture that case. So a different clause is explained over here. उपसर्गः तथा धातुः एतयोः मध्ये संहिता नित्या भवति, अतः प्रवहति इत्यस्य उच्चारणसमये प्रवहति इति न वक्तव्यम्। तृतीयं स्थलं यत्र संहिता नित्या अस्ति समासे। समासः यदा क्रियते तदा सर्वैः ज्ञायते पूर्वपदम् इति पदमस्ति, उत्तरपदम् इति पदमस्ति. So you clearly have two different padas, परन्तु तत्र संहिता अस्ति. अतः सीतापतिः इत्यत्र सीता स्पेस नो चेत् पॉज पतिः इति न वक्तव्यम्. मोर कॉमन एग्जांपल सपाद सप्तवादनम इत्यत्र सपाद पॉज सप्तवादनम इति न वक्तव्यम्. समासः अस्ति, समासे संहिता नित्या कंपल्सरी अस्ति, अतः अत्र सपाद सप्तवादनम इत्येव वक्तव्यम्. एतान् त्रीन् विषयान् विहाय अन्येषु स्थलेषु संहिता विवक्षाम् अपेक्षते. Your intention matters. If you want, speak it continuously, giving a samhita. If you want, take pauses, means lack of samhita. So vakye vidyamaneyoh dvayoh padayoh madhye संहिता वक्तुः इच्छां विवक्षाम् अनुसरति, अतएव नदी वहति इति विरामं स्वीकृत्य उच्चारणं शक्यं, नदी वहति इति विरामं विना अपि उच्चारणं साधुत्वम् एव प्राप्नोति. एतत् सर्वम् अस्माभिः किमर्थं दृष्टम् इति चेत् सन्धिः इति विषयः संहिता इत्यनेन सह बहु संलग्नः अस्ति. The two topics are extremely related to each other. केन प्रकारेण इति चेत् संहिता अस्ति चेत् सन्धिः अवश्यं भवति, संहिता नास्ति चेत् सन्धिः नैव भवति. So till now all of you have been studying that sandhi is optional. If I want to say Ramaha gacchati, I can say it without sandhi by saying Ramaha gacchati, or I can do a sandhi and I can say Ramo gacchati. The reality underlying all this rule is that samhita is the one where you actually execute a choice. संहितायाः विषये तत्र विकल्पः अस्ति. If there is a samhita, which means if there is continuous pronunciation, then sandhi must happen. If there is no samhita, then sandhi cannot happen. So technically speaking, the choice is not for sandhi. The choice is for samhita. You take two words Ramaha and Gacchati and you decide whether you want a pause or you don't want a pause. That is the place where you have a choice. As soon as you decide I don't want a pause, इत्युक्ते संहिता भवेत् इति चिन्तनं क्रियते चेत् sandhi is compulsory, so you must say Ramo gacchati. If you want a pause, इत्युक्ते संहिता नास्ति इति यदि निश्चयः क्रियते, तर्हि तत्र सन्धिः नैव सम्भवति. रामः पॉज गच्छति इत्येव वक्तव्यम्. Because this is a little complex, therefore in most of the books the general rule is sandhiः विकल्पेन भवति, परन्तु तत्र मूलः नियमः कः इति चेत् संहिता विवक्षाम् अनुसरति. संहिता अस्ति चेत् सन्धिः भवति, संहिता नास्ति चेत् सन्धिः न भवति. इदानीं पूर्वत्र अस्माभिः त्रिषु स्थलेषु संहिता नित्या अस्ति इति दृष्टम्. संहिता एकपदे नित्या अस्ति, धातु तथा उपसर्गयोः मध्ये संहिता नित्या अस्ति, समस्तपदस्य विषये संहिता नित्या अस्ति.
अतः तत्र सर्वत्र सन्धिः अवश्यं भवति. Let's take the example of dhatu and upasarga. So dhatu or a tinganta, to be more precise, apathat iti tingantam, anu iti upasargah. एतयोः मध्ये संहिता नित्या अस्ति, अतः एतयोः मध्ये सन्धिः अपि अवश्यं करणीयः. अतः अन्वपठत् इति सन्धिं कृत्वा एव शब्दः प्रयोक्तव्यः, अनु अपठत् इति शब्दः न प्रयोक्तव्यः. समस्तपदस्य निर्माणे अपि संहिता नित्या अस्ति, अतः सन्धिः तत्र अवश्यं भवति. अतः दैत्य प्लस अरिः इत्यत्र सन्धिं कृत्वा दैत्यारिः इत्येव वक्तव्यं, दैत्य अरिः इति न वक्तव्यम्. Now here I want to explain something important. When we say samhita asti chet sandhi avashyam bhavati, what I mean is that if there is a scope for sandhi, it will happen. Some students, earlier when I taught this, some students interpreted this statement as if there is a samhita, then sandhi must happen. If sandhi cannot happen, then the prayoga is wrong. So it's nothing like that. Sita and Pati. You have a samasa and you get Sita Pati. Now where will you do the sandhi? There is no scope for sandhi. So if there is no scope for sandhi, if there is no rule for sandhi, then there is no question of sandhi. यदि सन्धि विशिष्टः नियमः अस्ति, यदि तत्र सन्धिः भवितुम् अर्हति, तर्हि सः सन्धिः अवश्यं भवति इति अत्र आशयः. सो संहिता अस्ति चेत् सन्धिः भवति इत्युक्ते संहिता अस्ति चेत् सन्धिः कर्तुं शक्यते चेत् अवश्यं करणीयः इति आशयः अस्ति. एतान् सर्वान् विषयान् विहाय वाक्ये संहिता विवक्षाम् अनुसरति, अतः वाक्यस्य उच्चारण समये वाक्यस्य प्रयोगे सन्धिः वैकल्पिकः. अतः सः रामः मित्रं पश्यति इत्यत्र minor pause, so you have to technically take a minor pause. Sah ramah mitram pashyati, minor pause has to be taken. No chet ekatraiva sa ramo mitram pashyati, absolutely without a pause, sandhim krutva sa ramo mitram pashyati iti prayogah api sadhutvam prapnoti. इदानीं या कारिका पूर्वं दृष्टा संहितैकपदे नित्या नित्या धातूपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षाम् अपेक्षते. तस्यां कारिकायाम् एकः विषयः नोक्तः, तत्रापि संहिता अवश्यं भवति. So the karika enumerates a few places, but the karika misses out on one place. Padya rachanayam samhita nitya asti. If you are creating a line of a shloka, you must have a samhita, therefore you must have a sandhi. Padya rachanayam samhita nitya asti, अतः तत्र सन्धिः अपि अवश्यं करणीयः. सो अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः. It is not allowed to write this by saying अस्ति उत्तरस्यां दिशि देवतात्मा हिमालयः नाम नगाधिराजः. Writing poem has multiple rules. A certain chanda and so on must be satisfied. But even before that, the primary rule is that samhita tatra nitya asti, atah sandhihi api avashyam karaniyah. पद्यस्य अर्थः यदा लिख्यते, अन्वयः यदा लिख्यते, एक्सप्लेनेशन, तत्र तु गद्यवाक्यानि सन्ति, तत्र पद्यं न लिख्यते. अतः तत्र वाक्ये संहिता विवक्षाम् अपेक्षते इति न्यायेन संहिता विवक्षाम् अपेक्षते. So when you rewrite this statement as by doing an anvaya, you can do whatever you want. So उत्तरस्यां दिशि हिमालयः नाम नगाधिराजः देवतात्मा अस्ति. तत्र सन्धिं विना अपि वाक्यं लेखितुं शक्यते, परन्तु पद्यलेखनं यदा क्रियते तदा सन्धिः अवश्यं भवेत्. अन्ते एकः विषयः, पूर्वम् अपि मया अयं विषयः उक्तः आसीत्. समासस्य लेखनसमये संहिता नित्या अस्ति, अतः सन्धिः अपि नित्यः भवति इति उक्तम्.
परन्तु समासेन शब्दाः दीर्घाः भवन्ति, अतः बहुषु स्थलेषु सन्धिं विना डैश हाइफन इत्यस्य प्रयोगः अपि कृतः दृश्यते. सो सार्ध हाइफन एकादशवादनं, पादोन हाइफन अष्टवादनम्. एतादृशं लेखनं छात्राणां कृते अनुचितं नास्ति. So this is a modern style of writing and it is basically for adding clarity. स्पष्टता प्रतिपत्त्यर्थम् एतादृशं लेखनमस्ति. अतः प्रारम्भिकस्तरे न दोषाय, परन्तु तत्र हाइफन अवश्यं भवेत्. If there is no hyphen, it will mean there are two different words, in which case there will be a problem. So hyphen dash is actually an indication that the writer knows that there is a sandhi, but only for the sake of clarity the words have been shown separate. अतः अत्र एतादृशं लेखनं यदि क्रियते तर्हि हाइफन अवश्यं भवेत्, येन तत्र संहितायाः उपस्थितिः स्पष्टा भवति. एतादृशानां शब्दानां सार्ध देन् स्पेस और पॉज एकादशवादनम् इति लेखनं नैव करणीयं. तादृशं लेखनं सम्पूर्णरूपेण दोषाय अस्ति इति अत्र अन्तिमः विषयः मया वक्तव्यः. अनेन प्रकारेण अत्र अस्मिन् पाठे संहिता इति विषयम् अनुसृत्य तथा च सन्धि इति अपि विषयं स्वीकृत्य केचन बिन्दवः उक्ताः वर्तन्ते. अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 94तमः पाठः समाप्तः. भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 95तमः पाठः अन्यभाषीयशब्दानाम् इत्युक्ते प्रान्तीयभाषीयशब्दानां नो चेत् आङ्ग्लभाषायाः शब्दानामपि संस्कृते प्रयोगः कथं करणीयः इत्यस्मिन् विषये विशिष्टं नियमं वदति. So in the modern era, where we usually speak with a mix of languages, it is but natural that the words of the other language are imported in Sanskrit. How should these words be used in Sanskrit? So this is a general rule that the scholarly community has come up with. This is not something which Panini writes in Ashtadhyayi. Panini doesn't tell you about English and Kannada and other local languages in Ashtadhyayi. But अद्यतनकाले एतादृशाः प्रयोगाः दृश्यन्ते. Even when we speak our own language, whatever it is, Hindi, Kannada, whatever, we use words from other languages. अतः संस्कृतभाषायां तादृशं करणीयं चेत् किं करणीयम् इति तत्र पण्डितैः कश्चन नियमः कृतः अस्ति. तस्यैव इदानीम् अत्र अस्माभिः चर्चा क्रियते. So अन्यासु भाषासु विद्यमानानि नामपदानि, the names in other languages, संस्कृते तादृशानि एव अव्युत्पन्नरूपेण स्वीकर्तव्यानि. अतः तादृशानां शब्दानां संस्कृतव्याकरणस्य नियमान् अनुसृत्य विभक्तिप्रत्ययाः अपि भवितुम् अर्हन्ति. यथा मार्थायाः पुत्रेण डेविडेन उक्तम् अहं लण्डने निवसामि. So this is a statement where most of the words are in the other language. Martha संस्कृत शब्दः नास्ति, परन्तु it is a name of a person. So you take the word as it is, treat it like any other akaranta strilinga word. So Sita, Mala, Lata, tadrishameva Martha. So Marthayaha putrena David. Now how will you convert that into Sanskrit? You cannot. So use David as it is. अकारांत पुल्लिंगः शब्दः, तस्य तृतीया एकवचनं डेविडेन उक्तम् अहं लण्डने. So how will you convert London? You cannot. So लण्डने निवसामि. No चेत् you can add some suffixes. मार्था भगिन्याः पुत्रेण डेविड महोदयेन उक्तम् अहं लण्डन नगरे निवसामि. So these statements are also correct. परन्तु तादृशं दीर्घीकरणं नैव आवश्यकम्. मार्थायाः पुत्रेण डेविडेन उक्तम् इति उच्यते चेदपि न दोषाय इति अत्र आशयः. More interesting example is another example where Sanskrit words are incorrectly used in other languages and have become popular. So Savita
इति शब्दः वस्तुतः संस्कृते सवितृ मीन्स् सन् तस्य प्रथमा एकवचनरूपेण प्रयुज्यते. सो सविता इति शब्दः पिता इति सदृशः प्रथमैकवचनस्वरूपः, परन्तु अन्यासु भाषासु सविता इति शब्दः कन्यायाः नाम, नेम ऑफ अ गर्ल इत्यस्मिन् अर्थे प्रयुज्यते. So when there is a girl named Savita, this word is not actually technically correct Sanskrit word, परन्तु अन्य भाषीय शब्दः अस्ति इति स्वीकृत्य तादृशः एव सः शब्दः अत्र स्वीकर्तव्यः. So Savita has to be treated as आकारान्त स्त्रीलिंग शब्द. सवितायाः पुत्रः, सवितया सह मुंबई, treated as दीर्घ इकारान्त स्त्रीलिंग शब्द, मुंबय्यां निवसति. अनेन प्रकारेण अन्यासु भाषासु विद्यमानानि नामपदानि संस्कृत व्याकरणस्य नियमान् अनुसृत्य विभक्ति प्रत्ययान् स्वीकुर्वन्ति. परन्तु अन्यासु भाषासु विद्यमानाः ये संज्ञा भिन्न शब्दाः, words that are not names or technical terms, you cannot just use as they are, तेषां कृते संस्कृत प्रतिशब्दः प्रयोक्तव्यः. नो चेत् तत्र महोदय, नो चेत् पदार्थ इति किञ्चित् उपपदं योजनीयम्. सो प्रोफेसरेण उक्तम् इति न वक्तव्यम्. If you have a statement Davidena uktam, that is okay because David is a name, but professor is a profession, it's not a name. So professorena uktam इत्यस्य स्थाने प्राध्यापकेन उक्तं, व्याख्यात्रा, व्याख्यातृ इत्यस्य तृतीया एकवचनं, व्याख्यात्रा उक्तम् इति वक्तव्यम्. अनेनैव प्रकारेण अस्य ग्रुपस्य एडमिनः, I see this in so many conversations. Enthusiastic people who have just started speaking Sanskrit want to show off their knowledge, but they have no idea of most of the words in the language, so they end up doing this kind of bhel. Asya grupasya adaminaha. All these statements only show your lack of understanding. They don't show your Sanskrit knowledge. Avoid these statements. Asya ganasya niyanta. Asya samuhasya संयोजकः. Learn words properly and then use them. अनेन प्रकारेण अन्यासु भाषासु विद्यमानाः ये संज्ञाभिन्न शब्दाः तेषां संस्कृते प्रयोगः न करणीयः. तेषां कृते समानार्थकः प्रतिशब्दः प्रयोक्तव्यः. If you somehow don't get it, at least add a suffix. So Professor Mahodayena Uktam, Professor Varyena Uktam is at least acceptable. Asya Ganasya Edamina Mahabhagaha, acceptable. But don't use statements like Grupasya or Professorena, not acceptable. अनेन प्रकारेण अन्य भाषीय शब्दाः संस्कृते कस्मिन् स्थले प्रयोक्तुं शक्यन्ते, कस्मिन् स्थले प्रयोक्तुं न शक्यन्ते इति सर्वम् अस्मिन् पाठे विस्तरेण चर्चितमस्ति. अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 95तमः पाठः समाप्तः.